శ్రీగణేశాయ నమః. శ్రీసరస్వత్యై నమః. శ్రీగురుభ్యో నమః. మణిద్వీప వర్ణన. శ్రీ దేవి భాగవతాంతర్గత వ్యాస మహామునుల వారు జనమేజయులకు చెప్పినటువంటి మణిద్వీప వర్ణనని మనం ఇప్పుడు సులభంగా చదువుకుందాం. దీనిని ముఖ్యంగా గృహప్రవేశాల సమయంలో, ఆ తర్వాత ఇంట్లో చదువుకోవడం వల్ల మన ఇళ్లలో ఏదైనా వాస్తు దోషాలుంటే కనుక వెంటనే పోతాయి, అంతా శుభాలే జరుగుతాయి. ఏ ఏ కోరికలు కోరుకుంటారో ఆ కోరికలు వెంటనే తీరుతాయి. మణిద్వీపం అంటేనే మణి అంటేనే ప్రకాశించేటటువంటిది. అలాంటిది ఆ భువనేశ్వరి నిలయమైనటువంటి ఆ మణిద్వీప వర్ణనను మనం చదువుకుంటే ఆ తల్లి యొక్క అనుగ్రహంతో సకల శుభాలు కలుగుతాయి. అలాంటి మణిద్వీప వర్ణనని మనం ఇప్పుడు సులభంగా నేర్చుకుందాం. అథ శ్రీమద్దేవి భాగవతే ద్వాదశ స్కందే దశమోऽధ్యాయః. వ్యాస ఉవాచ బ్రహ్మలోకాదూర్ధ్వభాగే సర్వలోకోऽస్తి యః శ్రుతః మణిద్వీపः స ఏవాస్తి యత్ర దేవీ విరాజతే. సర్వస్మాదధికో యస్మాత్ సర్వలోకస్తతః స్మృతః పురా పరాంబయైవాయం కల్పితో మనసేచ్ఛయా. సర్వాదౌ నిజవాసార్థం ప్రకృత్యా మూలభూతయా కైలాసాదధికో లోకో వైకుంఠాదపి చోత్తమః. గోలోకాదపి సర్వస్మాత్ సర్వలోకోऽధికः స్మృతః తత్సమం త్రిలోక్యాం తు సుందరం విద్యతే క్వచిత్. గోలోకాదపి సర్వస్మాత్ సర్వలోకోऽధికः స్మృతః నతస్సమం త్రిలోక్యాం తు సుందరం విద్యతే క్వచిత్. ఛత్రీభూతం త్రిజగతో భవసంతాపనాశకం ఛాయాభూతం తదేవాస్తి బ్రహ్మాండానాం తు సత్తమా. బహుయోజన విస్తీర్ణో గంభీరస్తావదేవ హి మణిద్వీపస్య పరితో వర్తతే తు సుధోదధిః. మరుస్సంఘట్టనోత్కీర్ణతరంగశతసంకులః రత్నాच्छవాలుకాయుక్తో झषशङ्खसमाकुलः. वीचिसङ्घर्षसञ्जातलहरीकणशीतलः नानाध्वजसमायुक्ता नानापोतगतागतैः. विराजमानः परितः तीररत्नद्रुमो महान् तदुत्तरमयो धातुः निर्मितो गगने ततः. सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः. रक्षकानि वसन्त्यत्र मोदमानाः समन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः. नानागणैः परिवृतो देवी भक्तियुतैर्नृप दर्शनार्थं समायान्ति ये देवा जगदीशितुः. तेषां गणा वसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्षघण्टास्वनसमाकुलः. हयहेशाखुराघात बदरीकृतदिन्मुखः गणैः किल किलारावैः वेत्रहस्तैश्च ताडिताः. सेवकादेव सङ्घानां भ्राजन्ते तत्र भूमिपा तस्मिन् कोलाहले राजन् न शब्दः केनचित् क्वचित्. कस्यचित् श्रूयतेऽत्यन्तं नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च. वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरं महासारधातुनिर्मितमण्डलः. सालोपरो महानस्ति गगनस्पर्शि यच्छिरः तेजसास्याच्छतगुणः पूर्वसालादयं परः.
गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातयः सन्ति सर्वास्तास्तत्र सन्ति च निरन्तरं पुष्पयुताः सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः पनसावकुलालोध्राः कर्णिकाराश्च शिंशुपाः देवदारुकाञ्चनारा आम्रश्चैव सुमेरवः लिकुचाहिङ्गुलाश्चैला लवङ्गाः कट्पलास्तथा पटलामुचिकुन्दाश्च फलिन्यो जघने फलाः तालस्तमालाः सालाश्च कङ्कोला नागभद्रकाः पुन्नागाः पीलवः साल्व कावै कर्पूरशाखिनः अश्वकर्णा हस्तिकर्णा तालपर्णाश्च दाडिमाः गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तथा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः खर्जूरायूधिकास्तालपर्णैश्चैव तथेक्षवः क्षीरवृक्षाश्च खदिराः चिञ्चाभल्लातकास्तथा रुचकाः कुटजा वृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापीशतैः युक्ता इत्यादितरुजातीनां वनान्युपवनानि च नानावापीशतैर्युक्तान् एवं सन्ति धराधिपा कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धच्छायास्तरूत्तमाः नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिः नदीभिरतिशोभिताः पारावतशुकव्रातसारिकापक्षमारुतैः हंसपक्षसमुद्भूत वातव्रातैश्चलद्रुमम् सुगन्धग्राहिपवनपूरितं तद्वनोत्तमं सहितं हरिणायूथैः धावमानैरितस्ततः नृत्यद्बर्हि कदम्बस्य केकारावैः सुखप्रदैः नादितं तद्वनं दिव्यं मधुस्राविसमन्ततः कांस्यसालादुत्तरे तु ताम्रसालः प्रकीर्तितः चतुरस्य समाकारा उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरूणां पुष्पाणि काञ्चनाभानि भूमिपा पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समन्ततः तद्वनं रक्षितुं राजन् वसन्तेनर्तुनानिशं पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभाषाभूषितश्च पुष्पासवविघूर्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेरवदने सुमस्तबककन्दुकैः अतीव रम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदयायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनम् ताम्रसालादुत्तरत्र
सीससालः प्रकीर्तितः समुच्छ्राय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिका मध्ये सालयोस्तु द्वयो नृपा दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्यनाभानि कुसुमानि उत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नायकस्तस्य वाटिकाया नृपोत्तमा शुक्रश्रीश्च शुचिश्रीश्च द्वे भार्ये तस्य सम्मते सन्तापत्रस्थलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारः शोभितो राजन् शीतलाम्बुनिषेविभिः सीससालदुत्तरत्रापि आरकूटमयः शुभः प्राकारो वर्तते राजन् मुनयोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां वाटी मध्ये तयो स्मृता सालयोरधिनाथस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवचस्मृतः वज्रनिर्घोषमुखरश्च इन्द्रधन्वा समन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः नभश्रीश्च नभस्य श्रीः स्वर्वस्यारस्य मालिनी अम्बादुलानि रत्निश्च भ्रमन्ती मेघयन्तिका वर्षयन्ती चिपुणिका वारिधारा च सम्मताः वर्षर्तोर्द्वादश प्रोक्ताः शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिल नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिल नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्बूनि रागिचित्तसमानि च वसन्ति देवाः सिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च ये देव्यर्थं समर्पिताः ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्तः शरदृतुरनामयः इषुलक्ष्मीरूर्ध्वलक्ष्मीः द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गनाः सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैः वर्तते रौप्यसालकाः पारिजाताटवी मध्ये प्रसूनस्तबकन्विता दीप्यमानो महाशृङ्गैः वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणाः सर्वे अन्ये देवी दशयोजनगन्धीनि कुसुमानि समन्ततः
मोदयन्ति गणाः सर्वान् ये देवी कर्मकारिणः तत्राधिनाथः सम्प्रोक्तो हेमर्तुर्महो दीप्यमानो महाशृङ्गैः वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वे ये देवी कर्मकारिणः तत्राधिनाथः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणः सायुधः सर्वान् रागिणो रञ्जयन् नृपा सहस्रीश्च सहस्यश्रीः द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसालः सम्प्रोक्तः तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिताः कदम्बमदिराधाराः प्रवर्तन्ते सहस्रशः याभिर्निपीतपीताभिः निजानन्दोऽनुभूयते तत्रादिनाथः सम्प्रोक्तः शैशिरर्तुर्महोदयः तपस्रीश्च तपस्यश्रीः द्वे भार्ये तस्य सम्मते मोदमानः सहैताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्ना महानन्दसमन्विताः साङ्गनाः परिवारैस्तु सङ्घर्षः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालः कुङ्कुमारुणविग्रहः पुष्परागमयी भूमिः वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिता द्रुमाः वनभूः पक्षिणश्चैव रत्नपर्णजलानि च प्राकारो यस्य रत्नस्य तद्रत्नरचिता द्रुमाः वनभूः पक्षिणश्चैव रत्नवर्णजलानि च मण्डपामण्डपस्तम्भाः सरांसि कमलानि च प्राकारे तत्र यद्यत् स्यात् तत्समं भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसा स्याल्लक्षगुणः पूर्वसालात् परो नृप दिक्पालानि वसन्त्यत्र प्रतिब्रह्माण्डवर्तिनां दिक्पालानां समष्ट्यात्मा रूपास्फूर्जध्वरायुधाः पूर्वाशायां समुत्तुङ्ग शृङ्गापूरमरावती नानोपवनसंयुक्तो महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात्ततोऽधिका समिष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तप्रतापवान् देवसेनापरिवृतो राजतेऽत्रशतुकृतः देवाङ्गनागणयुता शची तत्र विराजते वह्निकोणे वह्निपुरे वह्निपूः सदृशी नृपा स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः याम्याशायां यमपुरी तत्र दण्डधरो महान् स्वभटैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः
నిజశక్తియుతో భాస్వత్ తనయోస్తి యమో మహాన్ నైరుత్యాం దిశి రాక్షస్యాం రాక్షసైః పరివారితః ఖడ్గధారీ స్ఫురన్నాస్తే నిరుతిర్నిజశక్తియుక్ ఖడ్గధారీ స్ఫురన్నాస్తే నిరుతిర్నిజశక్తియుక్ వారుణ్యాం వారుణో రాజా పాశధారీ ప్రతాపవాన్ మహాఝష సమారూఢో వారుణీమధువిహ్వలః నిజశక్తి సమాయుక్తో నిజయాదో గణాన్వితః నమస్తే వరుణే లోకే వరుణానీరతాకులః వాయుకోణే వాయులోకో వాయుస్తత్రాధితిష్ఠతి వాయుసాధన సంసిద్ధ యోగిభిః పరివారితః ధ్వజహస్తో విశాలాక్షో మృగవాహన సంస్థితః మరుద్గణైః పరివృతో నిజశక్తి సమన్వితః ఉత్తరస్యాం దిశి మహాన్ యక్షలోకోస్తి భూమిప యక్షాధిరాజస్తత్రాస్తే వృద్ధిరుధ్యాది శక్తిభిః నవభిర్నిధిభిర్యుక్తః తుందిలో ధననాయకః మణిభద్రః పూర్ణభద్రో మణిమాన్ మణికంధరః మణిభూషో మణిస్రగ్వి మణికార్ముకధారకః మణిభద్రః పూర్ణభద్రో మణిమాన్ మణికంధరః మణిభూషో మణిస్రగ్వి మణికార్ముకధారకః ఇత్యాది యక్షసేనాని సహితో నిజశక్తియుత్ ఈశానకోనే సంప్రోక్తో రుద్రలోకో మహత్తరః అనర్ఘ్యరత్నఖచితో యత్ర రుద్రోధిదైవతం మన్యుమాన్ దీప్తనయనో బద్ధపృష్టమహేషుధిః స్ఫూర్జద్ధనుర్వామహస్తో అధిజ్యధన్విభిరావృతః స్వసమానైరసంఖ్యాతః రుద్రైః శూలవరాయుధైః వికృతాస్యైః कराळास्यैः వమద్వన్నిభిరాస్యతః దశహస్తైః దశకరైః సహస్రభుజసంయుతైః దశపాదైర్దశగ్రీవైః త్రినేత్రైరుగ్రమూర్తిభిః అంతరిక్షచరాయే చ భూమిచరా స్మృతాః రుద్రాధ్యాయే స్మృతా రుద్రాః తైః సర్వైశ్చ సమావృతః రుద్రానీకోటిసహితో భద్రకాళ్యాదిమాతృభిః నానాశక్తి సమావిష్ట డామర్యాదిగణావృతః వీరభద్రాదిసహితో రుద్రారాజన్ విరాజతే ముండమాలాధరో నాగవలయో నాగకంధరః వ్యాఘ్రచర్మపరిధానో గజచర్మోత్తరీయకः చితాభస్మాంగలిప్తాంగః ప్రమథాదిగణావృతः నినద్దండమరుధ్వానైః బధరీకృతదిన్ముఖः అట్టహాసాస్ఫోటశబ్దైః సంత్రాసితనభస్థలः భూతసంఘసమావిష్టో భూతావాసో మహేశ్వరः ఈశానదిక్పతిः సోయం నామ్నా చేశాన ఏవ చ ఇది శ్రీమద్దేవీ భాగవతే మహాపురాణే ద్వాదశస్కందే మణిద్వీపవర్ణనం నామ దశమోऽధ్యాయः సర్వం శ్రీపరమేశ్వరీ అర్పణమస్తు. ఇది అథ ఈ మణిద్వీపములోని మిగతా భాగాలు కూడా వినాలనుకుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మీ అమూల్యమైనటువంటి అభిప్రాయాలని కామెంట్ రూపంగా తెలియచేయండి. మీ ప్రసన్నలక్ష్మి. ధన్యవాదాः.
श्रीमद्देवी भागवते द्वादशस्कन्धे एकादशोऽध्यायः। व्यास उवाच पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवान् दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाश्शतशो नृप मध्ये भुवि समासीनाः चतुष्षष्टिमिताः कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्ताः सान्तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्यस्थिताः सदा स्वस्वलोकजनैर्जुष्टाः स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जनमेजय पिङ्गलाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधाभिक्या माया संज्ञा वसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला चामला तद्वत् अरुणी पुनरारुणी प्रकृतिर्विकृतिसृष्टिः स्थितिः संहृतिरेव च सन्ध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यन्या सुरासुरविमर्दिनी लम्बोष्ठी चोर्ध्वकेशी च बहुशीर्षा वृकोदरी रथरेखाह्वया पश्चात् शशिरेखास्तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपाला स्यात् तत्पश्चात् मदनातुरा अनङ्गानङ्गमदना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चात् विश्वरूपोऽसुराधिका क्षयङ्करी भवेच्छक्तिः अक्षोभ्याच्च ततः परम् सत्यवादीन्यथ प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिमिता स्मृताः जलजिह्वासनाः सर्वा वमन्तो वह्निमुल्बनं जलं पिबामः सकलं संहरामो विभावसुम् पवनं स्तम्भयामोद्या भक्षयामोऽखिलं जगत् इति वाचं सङ्गिरन्ते क्रोधसंरक्तलोचनाः चापबाणधराः सर्वा युद्धायैवोत्सकाः सदा दंष्ट्राकटकटारावैः बधरीकृतदिन्मुखः पिङ्गोर्ध्वकेश्यः सम्प्रोक्ताः चापबाणकराः सदा शतक्षौहिणिकासेनाः एकैकास्याः प्रकीर्तिता एकैकशक्तेः सामर्थ्यं लक्षब्रह्माण्डनाशने शताक्षौहिणिकासेना तादृशी नृपसत्तमा किं न कुर्याज्जगत्यस्मिन् अशक्यं वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा शास्त्राणां गणना तद्वत् गणानां गणना तथा रथानां गणना नास्ति हयानां करिणां तथा शस्त्राणां गणना तद्वत् गणानां गणना तथा पद्मरागमयादग्रे गोमेदमणिनिर्मितः दशयोजनदैर्घ्येन प्राकारो वर्तते महान् भास्वज्जपा प्रसूनाभो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तद्वासि सदनानि च
पक्षिणस्तम्भवर्याश्च वृक्षावाप्यः सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहाः तन्मध्यस्था महादेव्या 32 स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेदसाले सन्नद्धा पिशाचवदना नृपा स्वर्लोकवासिभिर्नित्यं पूजिताश्चक्रबाहवः क्रोधरक्ते क्षिणाभिन्दी पचच्छिन्दिदहेति च वदन्ति सततं वाचं युद्धोत्सुकहृदान्तरः एकैकस्या महाशक्तेः दिशाक्षौहिणिकामता सेना तत्राप्येकशक्तिः लक्षब्रह्माण्डनाशिनी तादृशीनां महासेना वर्णनीया कथं नृपा रथानां नैव गणना वाहनानां तथैव च सर्वयुद्धसमारम्भः तत्र देव्या विराजिते तासां नामानि वक्ष्यामि पापनाशकराणि च विद्याहरिपुष्टयप्रज्ञा सिनीवालीकुहुस्तथा रुद्रावीर्या प्रभानन्दा पोषिणी वृद्धिदा शुभा कालरात्रिर्महारात्रिः भद्रकालीकपर्दिनी विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डाशिखण्डिनी निशुम्भशुम्भमथिनी महिषासुरमर्धिनी इन्द्राणी चैव रुद्राणी शङ्करार्थशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपि पालिनी अम्बिकाह्लादिनी पश्चात् इत्येवं शक्तयः स्मृताः यद्येताः कुपिता देव्यः तदा ब्रह्माण्डनाशनं पराजयो न चैतासां कदाचित् क्वचिदस्ति हि गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूम्यादि सर्वं हीरमयं स्मृतं गृहाणि वीथयोराथ्या महामार्गाङ्गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशाः दीर्घिकाश्रेणयो व्याप्तः तडागाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैकलक्षदासीभिः सेविता मदगर्विताः कालवृन्तधराः काश्चित् शशकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः तालवृन्तधराः काश्चित् शशकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काचित्थच्छत्रधारिण्यः चामराणां विधारिकाः नानावस्त्रधराः काश्चित् पुष्पकराम्बुजाः नानादर्शकराः काश्चित् कुङ्कुमलेपनं धारयन्त्यः कज्जलं च सिन्दूरचषकं पराः काश्चिच्चित्रकनिर्मात्र्यः पादसंवाहने रताः काश्चित्तु भूषकारिण्यो नानाभूषाधरावराः पुष्पभूषणनिर्मात्र्यः पुष्पशृङ्गारणकारिकाः नानाविलासचतुरा बाह्य एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपालेशवशात् तुच्छीकृतजगत्त्रयाः
एतादूत्य स्मृता देव्यः शृङ्गारमदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा अनङ्गरूपा प्रथमापि अनङ्गमदनापरा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगा स्यात् तथा भुवनपालिका स्यात् सर्वशिशिरानङ्गा वेदनानङ्गमेखला विद्युद्धामसमानाङ्ग्याः क्वणत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणाः बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तथैतासां प्राकारद्बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैडूर्यनिर्मितः दिशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैढूर्यभूमिः सर्वापि गृहाणि विविधानि च वीथ्योरथ्या महामार्गाः सर्वे वैडूर्यनिर्मिताः वापीकूपतडागाश्च स्रवन्तीनां तटानि च वालुका चैव सर्वापि वैडूर्यमनिर्मिता तत्राष्टदिक्षु परितो ब्रह्मादीनां च मण्डलं निजैर्गणैः परिवृतं भ्राजते नृपसत्तमा प्रतिब्रह्माण्डमातॄणां प्रतिब्रह्माण्डमातॄणां ताः समष्टय ईरिताः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डा सप्तमातरः अष्टमी तु महालक्ष्मीः नाम्ना प्रोक्तास्तु मातरः ब्रह्मरुद्रादिदेवानां समाकारस्तु ताः स्मृताः जगत्कल्याणकारिण्यः स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वार्षु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः दन्तिनः कोटिशो वाहाः कोटिशशिबिकास्तथा हंसाः सिंहाश्च गरुडा मयूरा वृषभास्तथा तैर्मुक्ताः स्कन्दनास्तद्वत् कोटिशो नृपनन्दना पार्ष्णिग्नाः समायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैडूर्यमनिसालस्यापि अग्रे सालः परं स्मृतः दिशयोजनतुङ्गोऽसौ इन्द्रनीलाश्मनिर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतडागाश्च सर्वे तन्मनिर्मिताः तत्र पद्मं तु सम्प्रोक्तं बहुयोजनविस्तृतं षोडशारं दीप्यमानं सुदर्शनमिवापरम् तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा कराली विकाराली च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मीः श्रुतिश्चैव स्मृतिर्धृतिः श्रद्धा मेधा मतिः कान्तिः आर्या षोडशशक्तयः नीलजीमूतसङ्काशाः करवालकराम्बुजाः समाकेठकदारिण्यो युद्धोपक्रान्तमानसाः
सेनान्यः सकला एताः श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विता एतत्पराक्रमं वक्तुं सहस्रास्योपनक्ष्यमः इन्द्रनीलमहासालात् अग्रे तु बहुविस्तृतः मुक्ताप्राकार उदितो दशयोजनदैर्घ्यवान् मध्यभूपूर्ववत्र प्रोक्ता तन्मध्येष्टदलाम्बुजम् सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिका देवी समानभोगस्ता इङ्गितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोधिस्ताः चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां पाणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तम अनङ्गकुसुमा प्रोक्तापि अनङ्गकुसुमातुरा अनङ्गमदनातद्वत् अनङ्गमदनातुरा भुवनपालातु सा अनङ्गमदनातद्वत् अनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशभराभीतिधरा अरुणविग्रहाः अनङ्गमदनातद्वत् अनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशभराभीतिधरा अरुणविग्रहाः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणम् मुक्तासालदग्रभागे महामरकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोनस्तादेव ताः शृणु पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगुणाभीतदण्डायुधधरः परः तदायुधधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्ति ये ब्रह्मविग्रहाः सन्ति गायत्री विग्रहाश्च ये व्याहृतीनां विग्रहाश्च ते नित्यं तत्र सन्ति रक्षकोणे शङ्खचक्र गदाम्बुजकराम्बुजाः सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहाः सन्ति मत्स्यकूर्मादयोऽखिलाः सावित्री विग्रहाये च सर्वे तत्र वसन्ति वायुकोणे परश्वक्ष मालाभयवरान्वितः महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी महारुद्रो वर्ततेऽत्र सरस्वत्यपि
तादृशी ये तु रुद्रभेदा स्युः रक्षणा स्यादयो नृपः गौरीभेदाश्च ये सर्वे ते तत्र निवसन्ति चतुष्षष्ट्यागमा ये च याचेन्याप्यागमा स्मृताः ते सर्वे मूर्तिमन्तश्च तत्र वै निवसन्ति अग्निकोणे रत्नकुम्भं तथा मणिकरण्डकम् दधानो निजहस्ताभ्यां कुबेरो धननायकः नानावीथिसमायुक्तो महालक्ष्मीसमन्वितः देव्या निधिपतिस्त्वास्ते स्वगुणैः परिवेष्टितः वारुणे तु महाकोणे मदनोरतिसंयुतः पाशाङ्कुशधरान् बाणधरो नित्यं विराजते शृङ्गारमूर्तिमन्तस्तु तत्र सन्निहिताः सदा ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य याः सन्ति नृपोत्तमा ताः सर्वा निवसन्त्यत्र महैश्वर्यसमन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः एते ब्रह्मादयः प्रोक्ता सेवन्ते जगदीश्वरम् महामरकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवालशालोऽस्त्यपरः कुङ्कुमारुणविग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगनारे रक्ता चतुर्थी तु करालिका महोश्चुष्मा पञ्चमे च पञ्चभूतसमप्रभाः पाशाङ्कुशभराभीति धारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालशालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महाशालोऽस्ति भूमिपा तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयास्येव तडागाश्च सरांसि च श्रीदेव्या एव ताराः स्युः ते तत्र निवसन्ति महाविद्या महाभेदाः सन्ति तत्रैव भूमिपा निजावरणदेवीभिः निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवताः सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत् तत्रत्यं वस्तुमात्रन्तु चिन्तामणिविनिर्मितं सूर्योद्गारोपलैस्तद्वत् चन्द्रोद्गारोपलैस्तथा विद्युत्प्रभोपलैस्तम्भाः कल्पितास्तु सहस्रशः येषां प्रभाभिरन्तस्तः वस्तु किञ्चिन्न दृश्यते इति श्रीमद्देवी भागवते महापुराणे 12 स्कन्धे पद्मरागादिमणिनिर्मितप्राकारवर्णनं नामैकादशोऽध्यायः। सर्वं श्रीपरमेश्वरी अर्पणमस्तु। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। अथ श्रीमद्देवी भागवते 12 स्कन्धे 12 स उवाच तदेव देवी सदनं मध्यभागे विराजते सहस्रस्तम्भसंयुक्ताः 4 मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः।
एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाः कान्त्या भ्राजन्ते मण्डपाः शुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्पलताः स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्र सा मल्लिका कुन्दवनिका यत्र पुष्कलकाः स्थिताः मल्लिका कुन्दवनिका यत्र पुष्पलताः स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्स्रवा नृपा महापद्माटवी तद्वत् रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितम् शृङ्गारमण्डपे देव्यो गायन्ती विविधैस्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयित्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थे मण्डपे चैव जगद्रक्षाविचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः स्परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्मविष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते पञ्चकुरा प्रोक्ताः फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्थं द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायं तदर्थाङ्गो महेश्वरः कन्दर्पदर्पणाशोऽद्यतु कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिनाभीतिपरुशून् वरञ्च निजबाहुभिः दधानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रकाशप्रतीकाशः चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशः त्रिनेत्रशीतलद्युतिः शुद्धस्फटिकसङ्काशः त्रिनेत्रशीतलद्युतिः वामाङ्के सन्निषन्नास्य देवी त्रिभुवनेश्वरी नवरत्नगणाकीर्ण काञ्चीदामविराजिता तप्तकाञ्चनसन्नद्ध वैढूर्याङ्गदभूषणा कनच्छ्रीचक्रताटङ्क विटङ्कवदनाम्बुजा ललाटकान्तिविभवा विजितार्थसुधाकरा बिम्बकान्तितिरस्कारी रदच्छतविराजिता लसत्कुङ्कुमकस्तूरी तिलकोद्भासितानना दिव्यचूडामणिस्फार चञ्चच्छन्द्रिकसूर्यका उद्यत्कान्तिसमस्वच्छ नासाभरणभासुरा चिन्ताकालम्बितस्वच्छ मुक्तागुच्छविराजिता पाटीरपङ्ककर्पूर कुङ्कुमालङ्कृतस्थनी विचित्रविविधाकल्पा कम्बुसङ्काशकन्धरा दाडिमीफलबीजाभ दन्तपक्तिविराजिता अनर्घ्यरत्नघटिता मुकुटाञ्चितमस्तका मत्तालिमो मालविलसत् अलकाढ्यमुखाम्बुजा कलङ्ककार्श्यनिर्मुक्ता शरच्चन्द्रनिभानना जाह्नवी सलिलावर्ता शोभिनाभिविभूषिता माणिक्यशकलाबद्ध मुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकार नयनत्रयसुन्दरी कल्पिताच्छ महाराग
पद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्ता रत्नकङ्कणशोभिता मणिमुक्ता सरापार लसत्पदकसन्ततिः रत्नागुलिप्रवितता प्रभाजाललसत्करा कंचुकी गुम्फितापार नानारत्नततिद्युतिः मल्लिकामोदधम्मिल्ल मल्लिका विसरावृता सुवृत्तनिबिडोत्तुङ्ग कुचभारालसा शिवा वरपाशाङ्कुशाभीति लसद्बाहुचतुष्टया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याजकरुणामयी निजसल्लापमाधुर्य विनिर्भत्सितकच्छपि कोटिकोटिरवीन्दूनां कान्तिं या बिभ्रती परा नानासखीर्दासीभिः तथा देवाङ्गनाधिभिः सर्वाभिर्देवताभिस्तु समन्तात्परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता ज्ञानशक्तिक्रियाशक्ति सप्तधातुवहानद्यो निधिभ्यान्तु विनिर्गताः सुधा सिद्ध्वन्तगामिन्यः ताः सर्वा नृपसत्तमा सा देवी भुवनेशानि तद्वामाङ्के विराजते सर्वेश त्वं महेशस्य यत्साङ्गादेव यत्नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिपा सहस्रयोजनायामं महान्तस्तत्प्रचक्षते तदुत्तरे महाशालाः पूर्वाः स्वाद्विगुणाः स्मृताः अन्तरिक्षगतं त्वेतत् निराधारं विराजते संकोचश्च विकासश्च जायतेश्च निरन्तरं पटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिपा देवी क्षेत्रे योत्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वाः तथा मृतवहाः पराः द्राक्षारसवहाः काश्चित् जम्बूरसवहाः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफलावृक्षाः व्यापकूपास्तथैव च यथेष्टफान्नफलदा नन्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधाधिकं तथा सर्वे युवानः सस्त्रीकाः सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्नाः केचित् सामीप्यतां गताः सरूपता गताः केचित् साश्नितां च परे गताः यायास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयस्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते
महाविद्याश्च सकलाः सम्याव इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्युत् कोटयोऽग्निस्तथैव च एतस्य भासा कोट्यंशेनापि ते समाः क्वचिद्विद्रुमसङ्काशं क्वचिन्मरकतच्छवी विद्युद्भानुसमच्छायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित् क्वचित्सिन्दूरनीलेन्द्रं माणिक्यसदृशच्छवी हीरसारमहागर्भ दगद्धगितदिक्तटं कान्त्यादावानलसमं तप्तकाञ्चनसन्निभं क्वचिच्चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नशृङ्गिसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैरत्नफलैः वृक्षैश्च परिमण्डितम् नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलं कोकिलाकाकलीलापैः शुकलापैश्च शोभितम् सुरम्यरमणीयाम्बुलक्षावधिसरोवृतं तन्मध्यभागविलसत् विकचद्रत्नपङ्कजैः सुगन्धिभिः समन्तात्तु वासितं शतयोजनं मन्दमारुतसम्भिन्न चलद्रुमसमाकुलम् चिन्तामणिसमूहानां ज्योतिषावितताम्बरं रत्नप्रभाभिरभितो दगद्धगितदिक्तटं वृक्षव्रातमहागन्ध वातव्रातसुपूरितं धूपधूपायितं राजन् मणिद्वीपायुतोज्ज्वलं मणिज्वालकसच्छिद्र तरलोदरकान्तिभिः दिन्मोहजनकं चैतत् दर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञतायाः सर्वायाः तेजसश्चाखिलस्य च ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञतायाः सर्वायाः तेजसश्चाखिलस्य च पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलाया दयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे तत्रैवान्तर्भवन्ति इति ते वर्णितं राजन् मणिद्वीपं महत्तरं महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणास्तु सद्यः सर्वपापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकत्वे तत् पठेन्नित्यं समाहितः भूतप्रेतपिशाचादि बाधा तत्र भवेन्न हि नवीनगृहनिर्माणे वास्तुयागे तथैव च नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं जायते नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते एतत् मणिद्वीपवर्णनपठनेन पारायणेन अखिलाण्डकोटिब्रह्माण्डनायिका श्रीभुवनेश्वरी माता सुप्रीता सुप्रसन्ना वरदा भवतु। एतत् सर्वं श्रीभुवनेश्वरी चरणारविन्दार्पणमस्तु। श्रीमात्रे नमः।
इति श्रीमद्देवी भागवते महापुराणे द्वादशस्कन्धे मणिद्वीपवर्णनं नाम द्वादशोऽध्यायः। ఈ మణిద్వీప వర్ణన 3 భాగాలు కూడా మీరు వినాలనుకుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మీ అమూల్యమైనటువంటి అభిప్రాయాలను కామెంట్ రూపంలో తెలియచేయండి. ధన్యవాదాలు.